ॐ सर्वे वै देवा देवीमुपदतु गाचितं मा देवीति सा प्रविदं मां ब्रह्मस्वरूपिणीमतं प्रकृतिपुरुषात्मकं जगत् शून्येजामानन्दोऽहं विज्ञानाविज्ञानि अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्यामवेद्यामजां मदश ऊर्ध्वरवजतिरीयवजाम् अहं रुद्रेऽपि वसुभिः चरामि अहमादितिरुतविचुदेवै अहमिन्द्राग्न्यमसिनाभ्योऽहं सोमं त्वरम्भो गणम् अहं ददामि द्रविणम् अविस्मते सुप्रापि यजमानाय शून्यति अहं राष्ट्रीसङ्गमनिवसुनादिगितोषि प्रथमाय ज्ञानमां शुभे पितरमचमधर्मो यनिरसन्दसमुद्री एवं वेद सदैवी सम्पदमाप्नोति। जय जगन्माता।